तत्र अक्षराम्बर इत्यस्मिन् अस्मिन् अधिकरणे अक्षराधिकरणे अम्बर इति पदेन भूताकाशः न गृह्यते। आकाशो अत्र न भूताकाशः किन्तु चिदंबर रूपा पारमेश्वरी शक्तिः। पारमे चिदंबर रूपा अर्थात चिदाकाश रूपिणी पारमेश्वरी शक्तिः चिदंबर। ये अस्य श्लोकः चिदंबरस्य रमणीयं कश्चित् निरूपणं वर्तते सौन्दर्यलहर्यां। विशुद्धौते शुद्धस्फटिकविशदं व्योमजनकं शिवं सेवे देवीमपि शिवसमानव्यसनिनि। ययो कान्त्या या कान्त्या यान्त्याः विलसति विलसति चकोरीव जगति। ययो कान्त्या यान्त्या शशिकिरण सारूप्य सरणी विधूतान्तर्ध्वन्ता विलसति चकोरीव जगति। तत्र चिदाकाशे चिदंबरे पारमेश्वरी शक्तिः चित्चन्द्रस्य कलात्मिका रूपेण षोडशकलात्मिका भूत्वा चिदंबरे चित्शक्तिः चित्चन्द्रस्य रूपेण चित्चन्द्रस्य कलारूपेण षोडशकलात्मिका भूत्वा तत्र विलसति। तस्यैव आकाशस्य अत्र अभिप्रायः। यद्यपि तत्र आकाश एव तत्र स्वीक्रियते न तु ब्रह्म, किन्तु अक्षराम्बर किं सूत्रम् आसीत्, अक्षरम् अम्बरान्त धृतेः। अम्बरान्त धृते अम्बरः अत्र भूताकाशः न भवति। भूताकाशः पंचीकृत पंचमहाभूतान्तरवर्ती आकाश इव स्थूलम्। अत्र उच्यते शिवं मुनिजी त्रिपुरा रहस्ये तत् हारितः वदति ऋषिः यत् सूक्ष्माकाशम् अपेक्ष्य परमाकाशं चित्ताकाशं परमाकाशम् अपेक्ष्य भौतिकं स्थूल आकाशः पाषाणवत् स्थूलं वर्तते। यः पाषाणम् अतिस्थूलं दुर्भेद्यम् एवमेव तद्वत् स्थूल पंचीकृत पंचमहाभूत निर्मितं भूताकाशः अतीव स्थूलं ततोपि सूक्ष्मं भवति। अपंचीकृत पंचमहाभूतात्मकः आकाशः ततोपि स्थूलं सूक्ष्मतरं भवति। चित्ताकाशः ततोपि सूक्ष्मतरं भवति। चिदाकाशः चिदाकाशादपि सूक्ष्मतरं भवति परमाकाशः। तत्र पंच व्योमाम्बा इत्यस्य निरूपणावसरे अस्माभिरधीतं क्व चिदगगनचन्द्रिकायाम्। आकाशो अत्र न भूताकाशः किन्तु चिदंबररूपा पारमेश्वरी शक्ति। तस्याः सर्वोपादान भूतायाः सर्वाधारत्वम् अस्त्येव आकाशो हि एवेभ्यः जायान् आकाशपरायणम् इति श्रुत्यन्तरसिद्धम्। अत्र चरमनिर्देशस्य अक्षरस्य सर्वाधारत्व प्रतिपादनैकपरतया इयं प्रश्नपरम्परा प्रवर्तिता। तथापि तत्सर्वाधारत्वं ब्रह्मलोकाधारे समापितम्। याज्ञवल्क्य ब्राह्मणे कस्मिन् ब्रह्मलोकाः उताश्च प्रोताश्च इति प्रश्ने ब्रह्मलोकस्य आधारत्वेन अपि तत्र चिदंबरस्य चिदाकाशस्य भवति। तो तत् याज्ञवल्क्यस्य भ्रान्त्युत्पादनेन तस्याधारान्तर प्रश्ने निरुत्तरस्य तस्याधारान्तरं नास्ति इति वचनेन वा पराजितो भवतु इति अभिसन्धाय तत्र प्रासंगिक निर्दिष्ट पृथिव्यादि सर्वाधारत्व लोकाधार प्रश्ने पुनः क्रियमाणे गार्गी आशय वित्त याज्ञवल्क्यस्तु तस्याः दुराशयम् अवगत्य तत्र कस्मिन् ओताश प्रोताश तत्र अतिप्रश्नं भवत्या अतिप्रश्नं क्रियते इति याज्ञवल्क्येन निर्वारिता। तो तत्र भीताः किन्तु अतिप्रश्नं विना सर्वेभ्यः ब्राह्मणेभ्यः याज्ञवल्क्यः कदाचित् पराजितः मा भूत् इति कृत्वा गार्गी ये कस्मै उद्दालकाय प्रश्ने उद्दालकं प्रति प्रश्नद्वयं कृतवती। तेन आकाशस्य यस्य प्रसङ्गः आगतः तथापि माण्डुकप्रतिन्यायेन
किञ्चित् पृष्ठतः गत्वा अग्रे सरामः इति कृत्वा अस्माभिः पुनः अस्य पुनरावलोकनं कृतम्। जलादिषु पृथिव्यादिधारकत्ववचनानाम् इव आकाशे सकलकार्यधारकत्ववचनस्यापि अक्षरस्य आकाशान्त सकलकार्यधारकत्वप्रतिपादनार्थतया तदैकवाक्यत्वेन तस्य स्वातन्त्र्याभावात्। अत्र वाक्यद्वयं वर्तते। अक्षरान्तर्गत अक्षरान्तर्गत आकाशस्य सर्वाधारकत्वं यद्वा स्वातन्त्र्येण आकाशस्य अम्बरस्यैव सर्वाधारकत्वम् इति वीप्सायां युक्त्या उभयोः ऐक्यं प्रतिपाद्यते। उभयोः तत्र सतु परमेश्वर एव उभयो वाक्यद्वयोर ऐक्यं वाक्यद्वयोर्भेदाभावं प्रतिपाद्य स ये सतु परमेश्वरः एव इति अभ्युपगन्तव्यम्। अस्यापि प्रसङ्गः यः अस्माभिः ज्ञातं लेतव्यं। कथमेतत्? इदानीम् अतः परमेश्वरात् अन्यत् अक्षरम् इति तस्य परमेश्वरस्य ओतप्रोतत्वविपदेशः तस्य परमेश्वरोपासनास्थानत्वाभिप्रायेण औपचारिको नेतव्यः। परमेश्वर व्यतिरिक्ते अक्षरे परमेश्वरेण ओतप्रोतत्वं तत् केवलम् उपासनास्थानत्व अभिप्रायेण औपचारिकः नेतव्यः इत्याशङ्क्य तत्र उक्तं परमेश्वरोपासनास्थानत्व अभिप्रायेण औपचारिकः तत् कथं स्यात् इति आशङ्कायाम् उच्यते। कथमेतत् ह्यः श्रुतम् आकाश धृतिमात्रम् औपचारिकतया नेतुं शक्यम्। आकाशधृति आकाश एव न तु परमेश्वरेण अधिष्ठितः अक्षरान्तरवर्ती आकाश। स्वातन्त्र्येण आकाशस्य एव तत्र उपासनास्थानत्वभिप्रायं तत्र औपचारिकतया नेतुं शक्यम्। आकाशधृतिश्रवणस्य आकाशगत सकलकार्याधारत्वोक्तिपूर्वकत्व सामर्थ्यात् सिद्ध्यन्त आकाशान्त सकलधृतिषु परमेश्वरात् अन्यत्र योजयितुं न शक्य। अर्थात परमेश्वरात् अन्यत्र अंबरे आकाशे और अक्षरांबर धृते आकाशे वा केवले आकाशे वा तत् योजयितुं न शक्यते। सामर्थ्ये शब्द इति इव उपचारः सम्भवः। तत्र उपचारः औपचारिकी यत्र विभक्त्यादि विभक्तिव्यत्ययः औपचारिकं भवति तो तत्र सामर्थ्ये सति सामर्थ्ये शब्द इव यथा समर्थपदविधि इति उक्त्या सामर्थ्ये सति तत्र औपचारिकं न सम्भवति। औपचारिकस्य आवश्यकता नास्ति। उदाहरत याज्ञवल्क्यप्रतिवचनं तु ब्रह्मलोकाधारप्रश्नस्य परमेश्वर अविषयत्वेपि ब्रह्मलोकाधार आकाश इति प्रतिवचने सति तदनन्तरम् आकाशाधारविषयः प्रश्नस्तद्विषयो भविष्यति इति दूरदृष्टिमता। तत्र याज्ञवल्क्येन एवं कस्मिन्नोताश्च प्रोताश्च इत्युक्ते ब्रह्मलोकाः कस्मिन्नोताश्च प्रोताश्च तत्र ब्रह्मलोकाधारस्य आकाश इति परमेश्वरविषयत्वे ब्रह्मलोकाधारः आकाश इति प्रतिवचने सति ब्रह्मलोकः अपि ब्रह्मलोकम् अपि आकाशे विधृतः। तत् प्रतिवचनं तु ब्रह्मलोकाधार प्रश्नस्य परमेश्वरविषयत्वेपि ब्रह्मलोकाधार आकाशः भविष्यति इति ब्राह्मणाः प्रतिवचनं करिष्यन्ति तत्र आक्षेप्स्यन्ति। एवं सति तदनन्तरम् आकाशः कस्मिन्नोतः ओतश्च प्रोतश्च इति प्रश्नः तस्य विषयः भविष्यति। तो एवं दूरदृष्टिमता याज्ञवल्क्येन पूर्वप्रश्नस्यैव पूर्वमेव गार्गी निवारणं कृतम् इत्येतदभिप्रायं चिदम्बरशक्तेः अतिरहस्य देवतात्वाभिप्रायं च उपपद्यते। तो चिदम्बरशक्तेः केवलम् आकाशः तत्र आकाशेऽपि अपञ्जीकृत महाभूत रूप आकाशस्यैव सर्वाधारकत्वं वा स्यात्। अक्षरान्तरवर्तिनः आकाशस्य सर्वाधारकत्वं नाम पूर्वोत्तरे अधिकरणे द्युभुवाधारत्वं तत्
न स्यात् द्युभुवाध्याधारत्वम् अपञ्चीकृत पंच सूक्ष्माकाशस्य एव तावत् स्यात् तो तच्च न युक्तम् अतएव आकाशः चिदंबरम् इत्येव युक्तिः युक्तम् इति भावः चिदाकाशः ननु आकाशश्चिदंबरम् अक्षरं द्विजीव इत्यपि संभवति आकाशः चिदंबरम् अक्षरं द्विजीवः तो अक्षरांतर अक्षरांबरांतः तो अक्षर अंतरवर्ती अक्षर नाम जीवः पुरा ये शास्त्रांतरेभ्यः कूटस्थो अक्षर उच्यते इति रीत्या जीवस्यापि अक्षरत्वं साधितम् अक्षरः जीव अक्षरं जीवः और तस्य अभ्यन्तरे यः आकाशः सब तद्भवति चिदंबरम् तो एवं अस्मिन् परिकल्पनायाम् अस्मिन् पक्षे का हानि यथा वा अरानाभौ समर्पिता एवं अस्मिन् प्राणे सर्वं समर्पितम् आकाशस्य जीवस्य अक्षरत्वं भो विद्यागतवचनबलात् जीवस्यापि देशकालवत् सर्वाधारत्वोपपत्तिः इति आशंका निराकरणार्थं सूत्रम् ये स्पन्दशास्त्री मते जीवस्यैव सर्वाधारत्वं भवति किन्तु तत्र गीतायां वर्तते शर्मा महाभागा भूमिरापो नलो वायु मनोबुद्धि हम मनोबुद्धिरेव च अहंकार दीने भिन्ना प्रकृतिरष्टधा अपरस अपरे अपरे वितस्तन्यां प्रकृतिं विद्धि में परां जीवभूतां ये धार्यते जगत् अत्र गीतासु अपि जीवस्य जगदाधारत्वम् असमर्थितम् सत्य ननु अक्षरांबर सकल देशकालात् तत्र सूर्यस्य जीवस्य सर्वाधारत्वं भवति अक्षरत्वं जीवस्य प्रसिद्धम् अम्बरस्य सकलाधारत्वम् अस्मिन् अक्षरस्य अक्षर एव जीवः अस्मिन् एका श्रुतिः अरा इव नाभौ समर्पिता एवम् अस्मिन् प्राणी सर्वं समर्पितम् इति भौमविद्यायाम् एव जीवस्यापि देशकालवत् सर्वाधारत्व उपपत्तेः इत्याशंका निराकरणार्थम् अग्रिमं सूत्रं प्रवृत्तम् कदाचित् जीवस्यैव अक्षरत्वम् और जीवस्यैव आकाशः चिदंबरम् तस्य अभ्यन्तरे जीवः अर्थात् चिदाभासः चिदाभास अंतर्गत आकाशः चिदाभास जीवांतरवर्ती आकाशस्यापि अत्र प्रसंगः सुसंगतम् इति कृत्वा इति कश्चित् केनचित् यदि पूर्वपक्षायितम् तस्य समाधानम् अग्रिमेण सूत्रेण क्रियते सा च प्रशासनात् ननु अम्बरान्तरधितिः प्रशासनाधीना न श्रूयते किन्तु सूर्यातिक कतिपयधृतिरिति चेत् सत्यम् इत्यः पूर्वपक्षं सा च प्रशासनात् अत्र प्रशासनात् अस्मिन् मन्त्रे तस्यैव अक्षरस्य क्वचित् एतस्यैव इति सुष्ठुतरः पाठः एतस्यैव अक्षरस्य प्रशासने गार्गी सूर्याचन्द्रमसौ विधृतौ तिष्ठतः अस्माकं पाठः भिन्नम् आसीत् तस्य एतस्यैव अक्षरस्य प्रशासने गार्गी सूर्याचन्द्रमसौ विधृतौ तिष्ठतः इत्यादिना प्रकृष्टा ज्ञानाधीना अवगम्यते सा च धृतिः नाम अक्षरांतरवर्ती अंबरस्य आकाशे सर्वस्य यत् धारकत्वं या धृतिः सा धृतिः तत्र प्रकृष्ट अज्ञानाधीना अवगम्यते अक्षरस्य प्रशासने सूर्याचन्द्रमसौ विधृतौ तिष्ठतः इति प्रकृष्ट ज्ञानाधीना अवगम्यते तज्जगत् शासनं जीवस्य न संभवति पुरा यत् प्रोक्तम् अक्षरनाम जीवः अपि भवितुं शक्नोति अंबरः चिदंबरः चिदंबरान्तरवर्ती जीवस्य सर्वाधारकत्वं गीतासु अपि अस्य उपोद्बलकत्वेन एकः श्लोकः वर्तते अपरेयमृतस्त्वन्यां प्रकृतिं वित्ति मे परां जीवभूतां महाबाहो ययेदं धार्यते जगत् तत्र जगतः धारकत्वं जीवस्य जगदाधारकत्वम् इति सुष्ठुप्रोक्तम् तो तत् निवारणाय सा च प्रशासनात् तो गीतासु यत् प्रोक्तं
जीवभूता महाबाहो जीवभूता प्रकृति ही सर्वं धारयति। अत्र जीवः नाम मुख्य एक जीवः कारण ब्रह्म विपेक्षया उक्तम्। कारण ब्रह्मणः जगदाधारत्वं वर्तते, कार्यब्रह्मणः जगदाधारत्वं वर्तते। कार्यब्रह्म च एक जीववाद प्रक्रियया अस्य सुष्ठु समन्वयः जायते। एकः मुख्यः जीवः, अन्ये सर्वे चिदाभासाः, चिदाभासानां जगदादि धारकत्वं न संभवति। येषां नास्ति तादृशं सामर्थ्यं कि मुख्य एक जीवे जगदाधारत्वं जगज्जन्मादि हेतुत्वं नूनं भवति इत्येव भगवतः तत्र आशयः। किन्तु अस्मिन् प्रकरणे जीवस्य अक्षरत्वं और आकाशस्य चिदंबरत्वं नाभिप्रेतं। तत्कथम् अग्रिमे प्रशासनात्। एतस्यैव अक्षरस्य प्रशासने गार्गी सूर्याचन्द्रमसौ विधृतौ तिष्ठतः इत्यादिना प्रकृष्ट अज्ञानाधीनावगम्यते। जगत शासनं जीवस्य न संभवति। एक एव रुद्रो न द्वितीयायतस्तुः। अर्थात एकस्येव सद्वितीयस्य यथा केचन ये इदानीं कार्यालयादौ बहवः ये स्टाफ इति नामधेयं मिलित्वा प्रशासन कार्यं कुर्वन्ति, तद्वत् जीवाः परमेश्वरः अपि बहून् सर्वं तस्य टीम भवति, तेन जगतः शासनं करोति। तदत्र निराकृतम्। एक एव रुद्रो न द्वितीयायतस्थुः इति जगत शासने द्वितीया भाव श्रवणात्। और जीवानां तु नानात्वं वर्तते। कस्य जीवस्य तत्र शासकत्वं, कस्य जीवस्य शासनं भवति। अतएव जगत् शासनं जीवस्य न संभवति। तो अक्षरस्य चिदंबर आकाशस्य चिदंबरत्वे सति अपि और जीवस्य अक्षरत्वे सति अपि शासनं जीवस्य न भवति। ऐश्वर्यं न भवति। ऐश्वर्यं पुरा प्रोक्तं सर्वाधारत्वं और सर्वनियामकत्वम्। अस्मिन्नेव शास्त्रे श्रीकण्ठाचार्येण ऐश्वर्यम् एवं परिभाषितं सर्वाधारत्वं सर्वनियामकत्वम्। इति जगत्शासने तु जीवपक्षे सर्वाधारत्वमपि न संभवति, सर्वनियामकत्वमपि न भवति। गीतासु यत् प्रोक्तं जीवरूपा महाबाहो येदं धार्यते जगत्, तत्र जगतः धारकत्वं मुख्य एक जीववाद प्रक्रियया तत्र अस्य समाधानं जायते। मुख्य एक जीववादः कार्यब्रह्म एव जगतः धारकत्वम् आधारत्वं तस्यैव जगज्जन्मादि हेतुत्वम् इति अद्वैतिनः अपि स्वीकुर्वन्ति। ब्रह्माद्वैतिनः। शिवाद्वैत पक्षे तु एक एव रुद्रो न द्वितीयायतस्थुः। तो एक ये रुद्रः भवति शिव एव, रुद्रः परमेश्वर एव भवति। तस्मिन् सद्वितीयत्वाभावात् जगदशासने रुद्रव्यतिरिक्तस्य कस्यचित् जीवादीनां तत्र स्थितिः न संभवति इति जगदशासने द्वितीयाभाव श्रवणात्। अतः परमेश्वर एव अक्षरशब्दवाच्यः। यस्य शिवार्गमुनि दीपिकाम् अवलोकयामः। सा चित् धृतिः ननु अम्बरान्त धृतिः प्रशासनाधीना न श्रूयते, किन्तु सूर्यादि कतिपय धृतिरिति चेत् सत्यं। यक्षराम्बर धृतिः एतस्यैव अक्षरस्य प्रशासने गार्गी सूर्याचन्द्रमसौ विधृतौ तिष्ठतः इत्यस्मिन् वाक्ये केवलं सूर्यचन्द्रादीनाम् एव केषाञ्चिदेव धृतिः अर्थात् धारकत्वं श्रूयते। सम्पूर्णस्य द्विभुवादि युक्तस्य ब्रह्माण्डजातस्य धारकत्वं अत्र न प्रोक्तं क्वापि। सत्यम् इति चेत् सत्यं तत् श्रवणमेव स्थालीपुलाकन्यायेन जगद सकल जगद ऋतेरपि तदधीनत्वं प्रत्याययिष्यति। तत्र स्थालीपुलाकन्यायेन, स्थालीपुलाकं जानाति बॉलीवुड जी? स्थालीपुलाक किं भवति? स्थालीपुलाक न्याय। स्थाल्यां तण्डुलानि पच्यन्ते। तो एकं तण्डुलम् आदाय यदि तत् तण्डुलं ये विक्लित्यादिभिः परीक्षितः तण्डुलं सिद्धम्, एकं तण्डुलं सिद्धं, तर्हि एवम् अनुमीयते कि सर्वाणि तण्डुलानि सिद्धानि। एवमेव इहापि एक देशे अर्थात सूर्यादीनां
सूर्याचन्द्रमसौ विधृतः विधृतौ तिष्ठतः इत्यनेन सूर्याचन्द्रमसौ इत्यनेन सम्पूर्णं जगज्जातं जगतः द्युभुवादीनाम् आधारकत्वं परमेश्वरस्य सिद्ध्यति। यदा तस्मिन् अगमर्षसूक्ते विवर्तते सूर्याचन्द्रमसौ धाता यथा पूर्वम् अकल्पयत्। तो सूर्याचन्द्रमसौ यथा पूर्वं सूर्याचन्द्रमसौ अत्र सूर्यमेव चन्द्रमेव अन्यत् किमपि नहि इति नास्ति अत्र अभिप्रायः। सूर्याचन्द्रमसौ धाता सूर्यचन्द्र युक्तं यत्किमपि पृथिव्यां सृष्टिजातं सम्पूर्णां सृष्टिं यथा पूर्वम् अकल्पयत्। धाता ब्रह्म एवं यहाँ भी केवलं सूर्याचन्द्रमसौ विधृतः विधृतौ तिष्ठतः इत्यनेन केवलं सूर्याचन्द्रमसौ द्वयोरेव अत्र प्रसङ्गः नास्ति, किन्तु यत् किमपि ब्रह्माण्डजाते यत् किमपि वर्तते तत्सर्वं परमेश्वरेण तेषां धारकत्वम् आधारत्वं परमेश्वरस्य एव भवति, अक्षरस्य एव भवति, अम्बरस्य एव भवति इति अत्र प्रत्युत्तरं दत्तम्। यथा हि लोके यथा हि लोके स्थाल्यां तुल्यपाकानां पुलाकानां एक सृदिमनायेन अन्येषाम् अविसिद्धता। एक तण्डुलमात्रस्य सिद्धे सम्पूर्णं तण्डुलं सिद्धम् इति सम्पूर्णं स्थाल्यां सर्वाणि तण्डुलानि सिद्धानि इति भक्तं सिद्धम् इति ज्ञायते। तद्वत् सूर्याचन्द्रमसौ इत्यादि प्रयोगेन इत्यादि व्यवहारेण सूर्यादिधृतेरक्षरप्रशासनाधीनत्वं प्रदर्शन अन्येषां धृतेरपि तथैव तदधीनत्वम् इति श्रुत्या प्रत्यायते तुल्यप्रकृष्टशासनरूपः सर्वत्र प्रकृति अप्रतिहेतो हेतु इति। तदधीनत्वम् इति श्रुत्या प्रत्यायते तुल्यः प्रकृष्टशासनरूपः सर्वत्र अप्रतिहेतो हेतुः। तत्र एतस्य अक्षरस्य प्रशासने प्रशासनं वित्यनेन अप्रतिहत हेतुः। इदानीं केनचित् नेत्रिणा किम् उक्तं मन्ये सर्वे जनाः तं विरुन्धन्ति नैवं तत्र भवति किं सर्वेषां नाराबाजी भवति। एवम् ईश्वरस्य प्रशासनेन भवति। ईश्वरस्य अप्रतिहत आज्ञासिद्धः ईश्वरस्य अप्रतिहतो हेतुः प्रकृष्ट शासनरूपः अप्रतिहत हेतोः न द्वितीयाय तस्थुः इति तैत्तिरीयश्रुतिपाठः। यदि सद्वितीयत्वे सति कश्चित् एकेन ईश्वरेण प्रोक्तं साधु सृष्टिः स्यात् अपरेण प्रोक्तं न संहारः स्यात्। एकेन ईश्वरेण प्रोक्तम् एवं स्यात् द्वितीयेन एवं न स्यात्। एवम् अन्योन्य कलह यष्टायष्टिर्भविष्यति। अतएव ईश्वरे सद्वितीयत्वं निरस्य अन्यत् कश्चित् यदा किं भवति निर्विरोधः भवति। एवमेव इहापि ईश्वरे सद्वितीयत्वं न परिकल्प्यते। न द्वितीयाय तस्तु इति तैत्तिरीयश्रुतिपाठः मन्ये अत्र प्रमादः। एको रुद्रः न द्वितीयाय तस्तु इति श्वेताश्वतरश्रुतिः वर्तते। तत्र अविशेषणस्य ये अस्मिन् क्वचित् पाण्डुलिपिषु अपि प्रमादः भवति। एक एव रुद्रः न द्वितीयाय तस्थुः इति तैत्तिरीयश्रुतिः मन्ये न भवति। ये एकस्तु भवति श्वेताश्वतरः, अपरः भवति जाबालश्रुतिः जाबालश्रुतिः। तत्र अविशेषणस्य परमेश्वरस्य द्वितीयाभावश्रवणेऽपि य इमान् लोकान् ईशत ईशनीयुः इत्यत्र श्वेताश्वतरे य इमान् लोकान् ईशत ईशनीयुः इति अथर्वशिरसि तद्वाक्य एको रुद्रन्तीयायतस्तु मन्ये अथर्वशिखोपनिषदि अपि एवं। तथा च जगतो यथा कथञ्चित् अनेकाधारत्वकल्पना सम्भवे अपि अनेक शास्त्रित्वकल्पनं न सम्भवति। शास्त्रित्वकल्पनं न सम्भवति भाव इति भावः। अनेक यथा कथञ्चित् अनेकाधारत्वकल्पनं
ये अनेकाधारत्वं भवति कथम यथा भवन्ति भुवि दत्तपदानि नृणां तवि भूमिः तस्य उपरि पाषाणाः मृत्तिकाया उपरि पाषाणं पाषाणोपरि पटलं पटलोपरि यदि पादौन्यस्य कश्चित् एवं ब्रूयात् तो तत्सर्वम् आपाततः भूमौ एव न्यस्तं भवति इति श्रीधराचार्यः लिखति। तो एवमेव अक्षराम्बरधृते अक्षरस्य अन्यत् यत्किमपि अक्षरे समाविष्टम् अक्षरे यत् अक्षरं यत्किमपि आकाशं यत्किमपि यस्य आहितं यत्किमपि आकाशस्य आधाररूपे आकाशे यत्किमपि आधेयं तत्सर्वम् आकाशे अन्योन्य आधाराधेयत्व तारतम्ये सत्यपि सर्वम् आकाशे आधेयम् इति स्यात् चेत् तन्न सम्भवति। तत्र न सद्वितीयत्व व्यावर्तनं क्रियते। क्व एकस्तु शीत्वाश्वतरे द्वितीयः अथर्वशिरसि और तृतीयः तैत्तिरीयः शोभनम बॉलीवुड जी। जी स्वामी जी। यथा कथंचित अनेकाधारत्व कल्पन संभवे अपि अनेक शास्त्रित्व कल्पनं न संभवति इति भावः। तत्र एकस्यैव शासनं स्यात् नैकानां शासनं न भवति। तत्र शंका क्रियते ननु दृष्टत्वादिकं जीव एव संभवति न परमेश्वर इत्याशंका निराकरणार्थं सूत्रम्। तो जीवे दृष्टत्वं भवति हंसाय दहर निलयाय निरीक्षकाय दृष्टत्वं जीवस्य भवति परमेश्वरे दृग्दृश्य विभागः न भवति। जीवे ये स्मर्यते केन ये रामचंद्र शर्मा महोदय जानन्ति जगपेक्षिये तुमुपेक्षा निहारे विधि हरि विधि सब हर सब बचावन है रे। ये भी न जाना ही मरम तुम्हारा और तुम को बर नहीं पार। तो ये हरे शंभो अभी दृश्यत्व साक्षी दृगेव न न न न न न उपलभ्यते साक्षी दृष्टा एव न उपलभ्यते। तो तत्र साक्षी परमेश्वर व्यतिरिक्तानाम् एव तत्र दृष्टत्वं जीवस्यैव सम्भवति परमेश्वरस्य नहीं इति आशंका निराकरणार्थं द्वितीयं सूत्रं प्रवृत्तम्। अन्यभाव व्यावृत्तेश्च प्रथमे तु प्रशासनात्। तो प्रशासनं सद्वितीयम् यथा लौकिकेषु विदृश्यते बहवः मिलित्वा प्रशासनं कुर्वन्ति। तो एवं यहाँ परमेश्वरस्य भी प्रशासने बहुनां स्यात्। तन्निवारणार्थं दशमं सूत्रम् एकादशमे सूत्रे अन्यभाव व्यावृत्तेश्च अन्येषां प्रशासकत्वं व्यावर्त पुराणादिषोऽपि अभिप्रेतं ये परमेश्वर व्यतिरिक्तः भगवद् व्यतिरिक्तः यः कश्चित् अपि शासनम् इच्छति ते असुराः सर्वे परमेश्वरेण निगृह्यन्ते निग्रहारः भवन्ति। तो अन्य भाव व्यावृत्तेश्च अन्ये असद्वितीयत्वस्य व्यावर्तनम् अपि श्रुतिभ्यः श्रुत्यन्तरेभ्यः सिद्ध्यति। अन्य भावो अर्थांतरत्व अत्र अन्य भावः अर्थांतरत्व ये पूर्व श्रुति ही परमेश्वर एव अक्षर शब्दवाच्यः इत्यस्मिन् अन्यत्वं प्रशासनम् और सा च तत् एतेषां पदानाम् अर्थान्तरे यदि ग्रहणं स्यात् चेत् तर्हि एतद्वा एतदक्षरं गार्गी अदृष्टं दृष्ट्रि अश्रुतं श्रोत्री अमतं मंत्री अविज्ञातं विज्ञात्री इति वाक्यशेषः परमेश्वराद् अक्षरस्य अन्यभावं व्यावर्तयति। तो सूर्याचन्द्रमसो विधृतौ तिष्ठतः इत्यनेनैव सर्वेषां प्रशासकत्वं परमेश्वरस्य कथं सिद्ध्येत एकलस्य। तो तत्र अग्रिमे मंत्रे एतदक्षरं गार्गी सैव अक्षरः तस्यैव अक्षरस्य धर्माणि प्रतिपाद्यन्ते। अदृष्टं दृष्ट्री स्वयं अदृष्टः अन्यान् दर्शयति तत्तु केवलं तज्जीवादीनां भवितुं न शक्नोति। अश्रुतं श्रोत्री यच्चक्षुषा न पश्यति येन चक्षुंसि पश्यन्ति तदेव ब्रह्म त्वं वित्ति नेदं यदिदमुपासते तल्वकारश्रुतिः। अदृष्टं दृष्ट्रि अश्रुतं श्रोत्री अमतं मंद्री अविज्ञातं विज्ञात्री इति वाक्यशेषः परमेश्वरात् अक्षरस्य अन्यभावं व्यावर्तयति। परमेश्वर व्यतिरिक्तानाम् अन्यभावः व्याव्रियते।
प्रणवजीवपक्षयोरदृष्टत्वादि विशेषित दृष्टत्वादि असंभवात्। प्रणवपक्षे तो एवं न भवति। अत्र प्रणवः, ये प्रणवः केवलं ये धर्मी विपेक्षया प्रणवः भवति, धर्म विपेक्षया वा। ये नव अवरक्षणे इत्यस्य अर्थान्त धातोः कति दशाधिकार्थाः सन्ति, तान् नियोज्य और प्र उपसर्गपूर्वकम् अर्थान्तरम् ऊहयित्वा प्रणवः, प्रणवपक्षेऽपि प्रणवस्य वाचकत्वम् एव तावद् भवति। तो तस्य साक्षात् किं प्रशासकत्वं न भवति, जीवस्य प्रशासकत्वं तु कथमपि न भवति। तो प्रणव जीवपक्षयोः अदृष्टत्वादिविशेषित दृष्टत्वादि संभवात्। यदि कदाचित् प्रणववाच्यस्य परमेश्वरस्य प्रशासकत्वं प्रशासनत्वं प्रशासकत्वं स्यात् चेत् तो तत्र दृष्टत्वं नास्ति। अश्रोत्रिम् अश्रुतं श्रोतृत्वं नास्ति, अमतं मन्त्रित्वं नास्ति। तो एवं सति प्रणवजीवपक्षयोः अपि व्यावर्तनं जातम्। अन्यभावव्यावृत्तेश्च, अन्यभावानां यद्वा भावयोः, अत्र द्वौ एव अत्र किं सन्ति पूर्वपक्षे, द्वौ एव पूर्वपक्षौ, अतएव अन्यभावयोः व्यावर्तनम् विशेषित दृष्टत्वादि असंभवात् इति अक्षराधिकरणम्, अक्षराम्मल धृत्यादिकरणम्। अतः परमेश्वर एव अक्षरम् इति निर्णयः इति अक्षराधिकरणम्। अस्य शिवार्कमणिदीपिका श्वः विचारयिष्यामः। अति किञ्चित् चिद्गगनचन्द्रिका अवलोक्यते। अच्छा जी। तो अस्य सर्वार्थ संकर्षण संयम्यस्य यमस्य जन्तुर्जगतो यमाय वपुर्महाग्रास विलास रागात् संकर्षयन्तीं प्रणमामि काली। आद्यायाः क्रमस्तुति क्रमस्तोत्र क्रमः अत्र न लिख्यते। ये क्रमकाली संहार सृष्टि संहार काली मन्ये यमकाली इति पदेन तत्र लिखितं। यत् त्रयोदश श्लोकेषु यमकाली सर्वार्थ संकर्षण संयमस्य यमस्य जन्तुर्जगतो यमाय, जगतस्य पदच्छेदः पदसंगति एवं भविष्यति कि यमाय यन्तुः नियामकस्य, यमस्य नियामकस्य अपि यमाय या कालं संकर्षयति ताम ताम यमकालीं यमकालीं नमामि। कीदृशी सा सर्वार्थ संकर्षण संयमस्य। संकर्षणं सर्वेषाम् अर्थानां संकर्षणं। ये एक सर्वार्थ संकर्षणम् अत्र उक्तम्। ये तत्र स्वच्छन्दे और अस्य पूर्वस्माभिः किम् अधीतमासीत्? वाञ्छितार्थं समनी अवस्थायां कालसापेक्षां समनी अवस्थातः अणुम् आकृष्य संकृष्य अनुमन्यां स्थापयति। अतएव भगवत्याः संकर्षणी कालकर्षिणी इति नाम। काली कालकर्षिणी, कालं पाशेन बद्धम् अणुं समनी अवस्थातः आकृष्य उन्मन्यां स्थापयति। अतएव भगवती कालकर्षिणी इति नामधेया। वपुर्महाग्रास विलास रागात्। भगवत्याः वपुः कीदृश महाग्रास विलास रागात्। महाग्रास विलास तत्र रक्तबीजे इति प्रसंगे भवति। जिज्ञे विस्तारितानना एकम् एव तेऽपि गगने गिलिता समस्ता। ये रक्तबीजा ये ते गगने गिलिता समस्ता, आकाशे सर्वे एकमुष्टम् एव भगवत्याः सर्वे निगिलिताः। तो महाग्रासः एकैकं कृत्वा यथा एकः तु भोजनं भवति, एकैकं तोकं ग्रसेत् ग्रासं भवति न।
तो एवं सम्पूर्णं यत्किमपि मेयजातं यद्वा प्रमात्र प्रमेयात्मिकां त्रुटिम् एकमुष्टम् एव एकस्मिन्नेव ग्रासे या आत्मसात् करोति। महाग्रास सा भवति तस्मिन् महाग्रासे अलङ्ग्रासे इति भवति उद्योगावभासन् चरवणम् और अलङ्ग्रासः हठमानः अलङ्ग्रासे अलङ्ग्रासे या भगवत्याः अलङ्ग्रासात्मिकायाः तत्र अलङ्ग्रासः भवति चतुर्थक्रमः तस्मिन् प्रसक्तायाः भगवत्याः अलङ्ग्रास वपुर्महाग्रास विलासरागात् तस्मिन् भगवत्याः रागः भवति यतोहि संहार सर्वान्ते संहारकाली भवति नक्तं महाभूतलये श्मशाने दिक्खेचरी चक्रगणेन साकम् अस्मिन् वीरावली स्तोत्रे भगवत्याः संहार कृत्य प्रामुख्येनैव भगवत्याः निरूपणं कृतम्। तो महाग्रास विलास रागात् अलङ्ग्रासे अतिरिक्तम् उतिरिक्तं रागं यस्याः तादृशी भगवतीं कालकर्षिणीं प्रणवामि इति क्रमस्तोत्रकारः। अत्र कालीम् इति यमकाल्याः संकेतः। यमकाली यद्यपि यमकाली इति यमं ग्रसति इति तु अतिलघु कृतान्तः यमः अपि तत्र भगवत्याः आत्मसात् क्रियते किन्तु यमस्यापि नियमनं यया भगवत्या क्रियते सा भवति यमकाली। अतः कर्षित समासभेदेन यमः आत्यायाः रूपत्वेन संहारकारकः यमः इति स्यात्। कीनाशः किं यमपर्यायः भवति किं यद्वा इन्द्रपर्यायः भगवता ज्ञातुं रामस्वामिमावहग कीनाशः कि- कीनासः संपदः यमराज यमः इति। यमः जी संपदः प्रणमन्ते स्वामिचरणः। नारायण विनाशं कीनाशो व्रजति धनदो याति निधना। जी कीनासः एकदा भागवतेऽपि प्रसङ्गः कीनास कीनाश इति पदम् आगच्छति। कीनाशः यमपर्यायः। संपदः महासंहारेऽस्मिन् विलसति सति त्वत्पतिरसौ। तो अत्र जी संपदः त्वत्पतिः अर्थात् कालाग्निरुद्रः भगवत्याः तमपि भगवती आत्मसात् करोति। कालाग्निरुद्रः लयमेति यस्याम् किन्तु अत्र वपुर्महाग्रासविलासरागात् भगवत्याः प्रवृद्धं वपुः यत्र महाग्रासः सम्पूर्णं मेयजातं विलङ्कारास्पदं यत्किमपि भुवि वर्तते तत् हमे प्रविलाप पूर्णाहन्तायां प्रविलापने अतीव रागाः यस्य सा भगवती रागवत् आम संकर्षयन्ती कालं संकर्षयन्ती यमोऽप्यति का बहुत अच्छा दर्शन करें कभी आपके माध्यम से। यमनं कालधर्म प्रापणमेव। अत्र यमनं कालधर्म प्रापणम् अपि यमस्य सर्वसंहारकत्वात् कालस्य काले प्रापणं काल तत्र नियमनं किन्तु अत्र विनाशं कीनाशो रजति धनदो याति निधनं महासंहारेऽस्मिन् विलसति सति त्वत्पतिरस। तत्र उभयोः अभेदमपेक्षया शक्तिरूपेण भगवती तत्र निवसति और शाक्तरूपेण भगवान् निवसति। अतः उभयोः अभेदमपेक्षया उभयत्रपि अस्य एनं योजयितुं शक्यते। यमनं कालधर्मप्रापणमेव पद्येन अनेन यमकाल्याः स्वरूपं लक्षणं च प्रतिपाद्य पर्यवसितनीत्या स्तुतिरेव अस्याः उच्यता इति भावः। अब चौपाई अस्य किं भविजी एकवारं पुनः पठ्यताम्। कालपालकमुखं शिवान्तकम् अम्ब कार्यकरणे नियच्छतः नैवं
कालपालकमुखं शिवान्तकम् 21तमः श्लोकः। कालपालकमुखं शिवान्तकं विश्वमवधिपतितोदबिन्दुवत् विश्वमब्धिपतितोदबिन्दुवत् पूर्णतां वहति यत्र दीप्तिचित् पूर्णतां वहति यत्र दीप्तिचित् खस्मरी त्वमिह साध्यकाल्यसि। स्मरी त्वमिह साध्यकाल्यसि। से साध्यकाली खस्मरी तत्र विश्वम अवधि पतितोदबिन्दवत्। यथा जगत् यत् बिन्दुः समुद्रे बिन्दुः निपतति और समुद्राकारतां प्राप्नोति, एवं संपूर्णं विश्ववैचित्र्यं तत्त्वात्मकं षड्भकारम् और द्विशताधिकचतुर्विंशति भुवनात्मकं विश्वप्रपञ्चं पुद्वदीभूतः भगवत्यां चिदम्बुधौ निपतति और तेन चित् समुद्रेण एकाकारतां प्राप्नोति। एवमेव भगवत्याः नाम साध्यकाली इति नाम भवति। इदानीं यमकाली अस्य जातं। ये तदम्ब सदिदं तु नेतिनः एतदम्ब सदिदं तु नेतिनः शङ्कया हृदि विकल्पलक्षणः हृदि विकल्पलक्ष यो यमः स खलु काल्यते त्वया यो यमास खलु काल्यते त्वया भूतसंयमनकेलिको विदः। भूतसंयमनकेलिकोविदः यो यमः भूतसंयमनकेलिकोविदः यमः त्वया काल्यते। सर्वभूतानां नियमने तर्हि एव नाम यमः। यमः नाम एव यमः। नामतोऽपि यमः नाम संयमति, सर्वान् नियमयति। तादृशः भूतसंयमनकेली तस्य विलासः क्रीडा किं भवति? सर्वेषां भूतजातस्य प्राणिजातानां नियमनं। भाषा किं भीतास्य वातः किं सूर्यस्तपति भीत्या तपति किं तत्र वर्तते भीषा एकः तैत्तिरीय उपनिषदि वर्तते। तो परमेश्वरेण तत् कथं भवति? यमरूपस्य भिया सम्पूर्णं विश्वव्यवहारं प्रवर्तते। तादृशः यमः त्वया काल्यते, आत्मसात् क्रियते। तो अनया शङ्कया विकल्पलक्षणः अस्माकं सदिदं तु नेतिनः शङ्कया अस्माकं हृदयं अन्यथा नीयते। तत् कथं भवतः यः सर्वं किं कर्तव्यविमूढता उत्पाद्यते, विपर्यासोत्पादनद्वारा किं कर्तव्यमूढता अस्माकं हृदये अतिशेरते, यत् सर्वार्थ सर्वेषामेव संयमने नियुक्तः यमः अपि त्वया नियम्यते। यमरूपस्वरूपस्त्वा रूपातीतस्वरूपगा सा कला लीयते यस्यां यमकाली तु सा स्मृता। यमस्वरूपरूपस्त्व अत्र भगवत्याः यथा सर्वेषाम् इन्द्राग्नियम निलरिवरुणवायु कुबेर और ब्रह्मा अनन्तादीनामपि सर्वान्तर्यामित्वात् सर्वेषाम् अंतरात्मत्वात् भगवतः तस्य यमस्यापि मृत्योरपि मृत्युर्भवति। मृत्युर्वा अस्य आत्मा भवति। एवं अस्य अधिकरणस्य प्रसंगः बहुविस्तरः वर्तते छान्दोक्य बृहदारण्यके और अन्यत्रापि। सा कला लीयते यस्यां यमकाली तु सा स्मृता। तदनन्तरम् अस्य प्रसङ्गः। इदानीं कार्यकारणनियामकस्य यमस्य शरीरेण काल्याः भयोत्पादनसामर्थ्यं निरुङ्कषं स्तौति। तर्हि अनेन यदि भगवत्या सर्वान् नियमयितुं यस्य तत्र शृङ्गः पटुः क्रीडा तत्र केलिपरायणः यमः भवत्या नियम्यते, तो यमस्य वरागस्य काचित् सत्ता एव नावशिष्यति। सर्वो जनाः स्वैराचार स्वेच्छाचारेण प्रवर्तयिष्यत। अर्थात् तत्र किं जगदान्ध्यम् एव स्यात्, व्यवहारोच्छेदः स्यात्, कोऽपि कमपि न भेत्स्यति। क्यों जी? जी सांतेन कस्य भीतिरेव न भविष्यति। तत्र लिखितं सर्वे केवलं कः आत्मज्ञः न बिभेत्। यतो हि आत्मज्ञः मृत्युरपि आत्मा भवति।
अतएव आत्मा मृत्युम न बिभेति। अन्ये सर्वे मृत्युभया स्वे स्वे व्यापारे प्रवर्तन्ते। तस्य प्रत्युत्तरम् अत्र दीयते अम्ब कार्यकरणे नियच्छतः अम्ब कार्यकरणे नियच्छतः पूर्णचित्पदमहोत्सवद्विषः पूर्णचित्पदमहोत्सवद्विषः तद्भिदस्य हृदये स्वशङ्कया जम्बितस्य हृदये स्वशङ्कया त्वं यमस्य वपुषासि भीषणा। त्वं यमस्य वपुषासि भीषणा। यदि भवत्या यमः नियम्यते तो यमः वराकः कमपि भीषयितुं न शक्ष्यति। तो यमः मृत्युभीतिर्व्येष्यति कोऽपि सर्वो जनः स्वैराचारेण। तत्र याज्ञवल्क्यः भगवत्सूर्यस्य पर्यायः अपि यमः वर्तते। पूषन्नेकर्षे यमसूर्य प्राजापत्य व्यूहरश्मि समूह तेजो यत्ते रूपं कल्याणकं तत्ते पश्यामि युसावसौ आदित्ये इत्यादिभिः यमः सूर्यस्य पर्यायः। तो यमस्य तत्र याज्ञवल्क्यः उपतिष्ठन् भगवतः किं भवति तत्र याज्ञवल्क्य उपस्थाने श्रीमद्भागवतस्य 12वें स्कन्धे वर्तते। प्राणिनां भयमुदीरयन्नटस् कालस्य प्राणिनां हृदये भयम् उदीरयन्नटसि भगवान् सूर्यनारायण यम इति पर्याय अपरपर्यायः भगवान् सूर्यः। तो स एव यमः यदि भगवत्या निगृह्यते य वपुर्महाग्रासविलासरागा तत्र यमः अपि यदि भगवत्या आत्मसात् क्रियते तो तर्हि किमवशिष्यते जगदान्त्यम् एव तावत् स्यात्। कोऽपि जनः नियमयितुं केनापि न शक्यते। अत एव अत्र उच्यते त्वं यमस्य वपुषासि भीषणा। यमस्य भीषणं यमः कथं भीषयति यमः जनान् भीषयति भीषयन् स्वस्वव्यापारे कथं नियोजयति तव शक्य यमे प्राणिनां भीषकत्वं भगवता ये कदाचित् नेपालानाम् उन्मत्तानां सर्पवृश्चिका इत्यादि भीतिर्न भवति। यतो हि तत् शक्तिरूपिणी भगवती तत्र न प्रविष्टा। मंदानां यत्र चित्शक्तिरूपिणी भगवती प्रविष्टाः तत्र प्रतिकूलस्य वर्जनाय भीतिर्भवति अनुकूलस्य आसादनाय प्रीतिर्भवति। तो एवं त्वमेव हे भगवती कालकर्षिणी त्वं यमस्य वपुषासि भीषणा। यमः नाम कश्चित् पृथक् भवत्याः व्यतिरिक्तं नास्ति। अत्र ब्रह्माण्डपुराणे कथानकं वर्तते यत् सर्वेपि भण्डासुरेण भीषिता सर्वेपि देवताः स्वर्गात् निराकृताः। ते यज्ञम् आयोजितवन्तः यज्ञे स्वं कलेवरं तत्र हुतवन्तः। तदनन्तरं सर्वेपि देवताः भगवत्याः उत्पादिताः। चिदग्निरूपिण्या भगवत्याः एव सर्वेपि देवताः समुत्पादिताः। अत एव यमरूपेण अपि भवती एव विराजमाना। त्वं यमस्य वपुषा सि भीषणा। यमस्य वराकस्य स्वातन्त्र्येण कमपि भीषयितुं सामर्थ्यं नास्ति कि यतो हि त्वं यमरूपम् आसाद्य तस्य भीषकत्वं तस्य विभीषकत्वं भवत्याः एव भवती एव यमरूपेण वर्तमाना। अत एव यमः सर्वान् भीषयितुं नियमयितुं समर्थः जायते। अम्ब कार्यकरणे नियच्छतः पूर्णचित्पदमहोत्सवद्विषः। तो कार्यकरणे नियच्छतः कार्यकरणे पूर्णचित्पद महोत्सवे नित्य लीनः तत्र कार्यकरण भावः इंद्रियाणि और इंद्रियार्थानां तत्र स्थितिर्न भवति। तो तस्मिन् भवति पूर्णचित्पदे। तो चित्पद नाम महोत्सवे ये पूर्णां स्थितिम् अवाप्य विश्रान्तिम् आनन्दं रसं चमत्कारं समवाप्य तस्य विद्विषः अर्थात किं भवति व्युत्थान संस्काराणां उबोधबलगत्वेन व्युत्थान संस्काराणाम् उबोधबलगत्वेन यत्र तु चित्पद महोत्सवस्य
द्वेषिणः वित्थानसंस्काराः भवन्ति तत्र कार्यकारणे वृत्तिं नियच्छति मनोबुद्धि चित्त अहंकार और ज्ञानेन्द्रिय कर्मेन्द्रिय इत्यादि रूपेण बहिर्मुखतया विक्षिपन्ति तो एवं हृदये स्वशंकया ये जम्भितम् स्वशंकया त्वं यमस्य वपुषासि भीषणा बहिर्मुखतया प्रसृतानां हृदये त्वं यमरूपेण भीतिम् उत्पादयति भीतिं भयं जनयति तो मैवम् आशंकितव्यं यत् यमस्य नियमनात् सर्वेपि यमस्य एव तत्र जगत्याः नियमन शक्तिरेव न भविष्यति तन्न आशंकितव्यं यतो भवती भवत्याः एव रूपे भवती एव यमादिरूपेण विराजमाना एम्ब कार्यकरणे प्रवृत्तिविषये नियच्छतो नियन्तुः प्रतिरोधिनः पूर्णं यत्पदं पूर्णाहन्तात्मकं ज्ञानं तदैव पूर्णाहन्ता ज्ञानं महोत्सवः भवति जगदीपान रसमहोत्सवः भवति यत्र येषु विषयेन्द्रिय सन्निकर्ष सच्चंदन वनितादि विषयेन्द्रिय सन्निकर्ष जन्य भोगेषु असतसु अपि यत्र तत्र स्वात्मानन्दः यत्र परमानन्दः विराजमानः विश्रान्ति चमत्कृतिः यत्र भवति तस्यैव नाम महोत्सवः ये लोके यत् पार्टी इत्यादिकं क्रियते ये कूर्दनं फूर्दनं नृत्यगीतवादित्रं तन्न भवति महोत्सवः तो तादृशं महोत्सवं पूर्णाहन्तात्मकं ज्ञानं महोत्सवः चिदानन्दात्मस्वरूपलाभात् उत्कृष्टस्य लाभस्य जगति असंभवः चिदानन्दात् अधिकं अर्थात् परम प्रेयास्पद प्रेमास्पदत्वं भवति पुत्रकलत्र इत्यादिषु सच्चन्दनवनितादिषु किन्तु तद्व्यतिरिक्तेषु परमानन्दत्वं नैव भवितुं शक्नोति अत एव प्रवर्तमाना रोधिन्या हृदये मनस्जुम्बितस्य यमस्य प्रोक्तविषयकल्पात्मकदेवस्य वपुषा शरीरेण उपाधिभूतेन त्वं कालीशक्तिर्भीषणा महाभयजनिका स्वतः भवत्या कस्मैचित् भीषणं न शक्यते तत्र कश्चित् सद्वितीयत्वालाभात् कः कं भीषयेत् तो यमरूपेण सृष्टिं सृष्टिप्रपञ्चं व्युत्पाद्य तस्य च नियमनाय यमं यमरूपम् आसाद्य तस्य सृष्टिं यथावत् भवति नियमयति ये महाकविना केवलं सहज विलासेन यदा कः आसीत् ये हर्षः श्रीहर्षः सरस्वतीं विद्याम् आराध्य यन्मानः तत्र प्रगल्भः जातः पंडितः जातः ये तस्य वचांसि केनापि नाधिगम्यन्ते पुनः स सरस्वत्याः पुरतः निवेदितवान् ईदृशं सारस्वतम् अस्माकं तु निष्प्रयोजनं यत् केनापि नावबुध्यते यदि गुणग्राहकाः एव सन्ति नैव सन्ति सारस्वतेन किं करिष्यामः भगवत्या प्रोक्तं यत् रात्रौ शयनकाले तक्रं पिब और आर्देन वस्त्रेण शिरः संवेष्ट्य किञ्चित् प्रज्ञामान्द्यं भविष्यति तेन मनुष्येषु मर्त्यानां बोधगम्यः तव वचांसि भविष्यन्ति तो एवं एव इहापि महाकविना यत् सहजं यत् प्रोक्तं तत् येन यदिन केनापि तत् अधिगन्तुं न शक्यते सुकरतया अधिगन्तुं न शक्यते अत एव टीकाकृतिभिः महता पुण्येन यत्किमपि अस्य अर्थम् ऊहितं तदनुरूप एव व्याख्या क्रियते अस्मदादिभिः अथ इदानीं द्विविधप्रतिबन्धावसारेण काल्याः स्तुतिं ग्रन्थकारः प्रस्तौति प्रथमः प्रतिबन्धः किम् आसीत् कार्यकारिणे निक्षेपः बहिर्मुखतया अवस्थिते और द्वितीयः प्रतिबन्धः आसीत् विकल्पलक्षणः एकः प्रतिबन्धः द्वितीयः कार्यकारणे यद् पूर्णमहोत्सव पूर्णचित्पदमहोत्सवे महोत्सवस्य प्रतिद्वन्द्वित्वेन द्वितीयः प्रतिबन्धः
एवम् उभयोः द्विविधप्रतिबन्ध अवसारणेन काल्याः स्तुतिं गन्धकारः प्रस्तौति वित्तदार मुखभोग्यगामिनी मुखभोग्यगामिनी वित्तदारमुखभोग्यगामिनी या ममेत्यभिमतिर्मदोत्थता या ममेत्यभिमतिर्मदोद्धता साभ्यहङ्कृतिरनात्मनि स्थिता याप्यहङ्कृतिरनात्मनि स्थिता मृत्युरूपमुभयं तवासनम्। मृत्युरूपमुभयं तवासनम्। तो द्विप्रकारा मृत्युर्भवति। एका भवति पूर्णाहन्ता एकस्तु भवति मृत्युः एव। मृत्युः नाम यत्र पुनः जननानन्तरं मृत्युरनन्तरं जन्म तत् असहजं मृत्युः भवति पशूनां। द्वितीयं मृत्युरूपं मृत्युर्भवति पूर्णाहन्तात्मक पराहन्तारूप द्वितीय प्रथम पराहन्तारूप प्रथम मृत्यु। तदनन्तरं मृत्युरेव न भवति। तदनन्तरं न तु मृत्युर्भवति न तु मृत्युभीतिर्भवति। ये प्रायशः वीराणाम् एवं विधा दीक्षा भवति। वित्तदार मुखभोग्यगामिनी या ममेत्यभिमतिर्मतोत्तता। एक ममत्व अहं ममत्व पुरा एकवारं ममेत्यहङ्कार क्रियाकलाप अस्मिन्नेव वीरावली स्तोत्रे आगच्छति। मतिर्मदोद्धता या मतिः यापि अहङ्कृतिरनात्मनि स्थिता। एकस्तु अहं ममः अनात्मनि आत्मबुद्धिः अनात्मनि अहंता। ये अनात्मनि आत्मबुद्धिः एका और वित्त दार मुख भोग्यगामिनी या मम ममत्व अहमिदं ममेदं एषु सत्सु अहं भवामि एषु असत्सु अहं न भवामि इत्याकारका या मद औद्धत्यं भवति या च अहङ्कृतिरनात्मनि स्थिता। अनात्मभूते देहादौ या आत्मबुद्धिर्भवति तत्र द्विप्रकारं भवति मृत्युः और उभयोः द्विप्रकार मृत्योरुपरि भगवत्याः आसनं वर्तते। तत्र प्रेतासनम् अर्थात् प्रेतानाम् आसनं न भवति। मृतकानाम् आसनं न भवति। मृत्योरेव आसनं भवति। अतएव मृत्युं नमाम्यहम्। नृसिंहस्य भगवतः मन्त्रे मृत्युं नमाम्यहम् द्विवारं मृत्योरपि मृत्युं नमाम्यहम्। तो एका मृत्युः विषयेन्द्रिय सन्निकर्षजन्य भोगेषु प्रसक्ति तेषु अहंता ममत्वं औद्धत्यं तेषु सत्सु औद्धत्यं असत्सु वैकल्यं एका मृत्यु। अपरा मृत्युः अनात्मनि आत्मनि आत्मत्वार्जवान अनात्मनि अनात्मवस्तुषु अहङ्कृतिः। तो एवं द्विप्रकारा या मृत्युः तस्य मृत्योरुपरि भगवत्याः अमृतत्वात्मिकायाः आसनं भवति इति अत्र अस्मिन् विचार्यते। अस्य विचारः श्वः भविष्यति। अंतरनिरिन्धन समिन्धनमेधमाने मोहान्धकार परिपन्थिनि संविदग्नौ कस्मिंश्चिदद्भुतमरीचि विकास भूमौ विश्वं जुहोमि वसुधादिशिवावसान्। ये मृत्यु सेचनं काममाश्चर्यं भवतु नाम अत्र मृत्योः विश्वमम्ब कुरुषे शवासनं। ये कीदृशे शवासने भगवती उपविष्टा तस्य आध्यात्मिकं रहस्यम् अस्मिन् अत्र प्रतिपाद्यते। शवः अत्र शवः न भवति। कुणपः अत्र शवः न भवति। बहिर्मुखतया ये के च आत्महनो जनाः ये आत्मानं मारयन्ति परमात्मानं न जानन्ति उभयविधाः येषां मृत्युः तेषाम् उपरि भगवत्याः आसनं भवति। अत एव लौकिकै साधारणैः तत्र ये शास्त्रानभिज्ञैः ये भगवती शवारूढ़ा इति वासरनयन शवासन सोहै इति तत्र येषां गायनम् एव क्रियते। किन्तु शवासनस्य तात्पर्यं महाकविना अस्मिन् श्लोके निगृहीतम्। इतः अस्य विचारः श्वः भविष्यति। ओम नमो अहं पदार्थाय लोकानां सिद्धिहेतवे चिरानन्दरूपाय शिवाय परमात्मने ओम नमः शिवाय सततं पंचकृत्य विधायिने चिदानंद घटस्थ परमार्थ अच्छा जी। Number 9 answer.
ठीक रब है आप। बाद में करने से नहीं होता भाई, टाइम पे करना चाहिए।